नमः शङ्कराय च मयस्कराय च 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 नमः शङ्कराय च मयस्कराय नमः शङ्कराय च मयस्कराय च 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 नमः शङ्कराय च मयस्कराय च
नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय नमः शङ्कराय च मयस्कराय च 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 नमः शङ्कराय च मयस्कराय नमः शङ्कराय च मयस्कराय च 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 नमः शङ्कराय च मयस्कराय नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय च नमः शङ्कराय च मयस्कराय